नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च अनेयसे च नमो वृक्षेभ्यो ऋषेभ्यो नमस्ताराय नमस्तम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाशिवतराय च नमस्तीर्जाय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्रणाय च नमः आधार्याय च लापुय् नमः आधार्याय च लाद्याय च नमः श्रेष्ठाय च फेन्याय च नमः श्रीकत्याय दुर्भाग्याय च नमः हिरण्याय दुर्मत्याय च नमः किगुंसराय च क्षयनाय च नमः कपद्दिने च पुलस्त्रे च नमः गोष्ठाय च वृक्षाय च नमः सर्प्याय च केक्याय च नमः काट्याय च वरेष्ठाय च नमः अग्रवजाय च नवेश्वयाय च नमः पाकुंसव्याय च यस्याय च नमः शुष्काय च हृत्याय च नमः लोप्याय च लप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पन्नाय च पन्नसज्जाय च नमः उपकर्माणाय च विघ्नते च नमः केदे च प्रकेदे च नमः वैकल्येभ्यो देवानागमृतयेभ्यो नमः विक्षेणकेभ्यो नमः विजन्मत्केभ्यो नमः नरघतेभ्यो नमामि वत्केभ्यः द्रापयन्तु संस्कृते दरिद्रण्यलो